इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका कामना झा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदिना अद्य नवदिल्ल्यां ग्रीसस्य प्रधानमन्त्रिणा किरियाकोस् मित्सोताकिस् इत्यमुना सह द्विपक्षीयवार्ता कृता। केन्द्रेण कृषकनेतारः पञ्चमचक्रस्य चर्चायै आमन्त्रिताः सहैव पञ्जाबसर्वकारः व्यवस्थास्थापनार्थम् अपि सम्बोधितः। भारत-चीनदेशयोः मध्ये कोर् कमाण्डर् स्तरीयोपवेशनस्य 21तमं संस्करणं चुशूल् मोल्डो सीमनि समायोजितम्। प्रख्यातः संवैधानिक न्यायविदः फली नरीमन इत्यस्य अद्य नवदिल्ल्यां निधनम् अभवत्। अपि च विश्व टेबल टेनिस् प्रतिस्पर्धायाम् अद्य दक्षिणकोरियादेशस्य बुसान नगरे भारतीया महिलादलेन इटलीनगरं 3-0 इति अङ्क-अन्तरालेन पराजितम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदिना अद्य नवदिल्ल्यां ग्रीसस्य प्रधानमन्त्रिणा किरियाकोस् मित्सोताकिस् इत्यमुना सह द्विपक्षीया वार्ता कृता। उभाभ्याम् अपि देशाभ्यां विभिन्नक्षेत्रीय अन्ताराष्ट्रियप्रकरणानि आलक्ष्य चर्चा विहिता। वार्ता अनन्तरम् उभयोः देशयोः प्रधानमन्त्रिणौ संयुक्तसंवाददाता सम्मेलनम् अपि सम्बोधितवन्तौ। ताभ्यां कथितं यत् आतङ्कवादप्रकरणे उभयोः देशयोः चिन्ता समाना एव अस्ति। अवसरे अस्मिन् उभाव अपि देशौ उच्चशिक्षायाः क्षेत्रे परस्परसहयोगार्थं सहमतिं प्रकटितवन्तौ। श्रीमोदिना प्रोक्तं यत् जलपोताश्रयसम्पर्कः सर्वोच्चप्राथमिकतायाः क्षेत्रम् अस्ति। प्रधानमन्त्री मोदिना प्रोक्तं यत् वार्तायै सार्थकी उपयोगी च समजायत। श्री मित्सोताकिस् इत्यमुना प्रोदीरितं यत् उभौ देशयोः द्विपक्षीयसम्बन्धान् प्रोत्साहयितुम् एवं रणनीतिकस्तरे अपि तान् संवर्धयितुम् आकाङ्क्षिणौ स्तः। तेनोदीरितं यत् अस्मिन् अवसरे कृषि, पर्यटन, साइबर क्षेत्रं समेत्य विभिन्नक्षेत्रेषु सहयोगं संवर्धयितुं चर्चा समभवत्। इतः पूर्वम् उभयोः देशयोः प्रतिनिधिमण्डलस्तरीया चर्चा अभवत्। श्री मित्सोताकिस् इत्येषः भारतस्य 4-दिवसात्मकयात्रायै समागताः। श्री मित्सोताकिस् अद्यतन आरभ्य फरवरी मासस्य 23 दिनाङ्कं यावत् नवदिल्ल्याम् आयोज्यमाणे 9मे रायसीना-संवादे मुख्यातिथिः मुख्यवक्ता च भविष्यति। एथेन्स् प्रति गमनात् पूर्वं सः मुम्बईनगरम् अपि गमिष्यति। इतः पूर्वं श्री मित्सोताकिस् इत्येतस्य अद्य प्रातः राष्ट्रपतिभवनस्य प्राङ्गणे औपचारिकं स्वागतम् अपि विहितम्। तेन राजघाटे महात्मा गान्धिनम् अपि श्रद्धाञ्जलिः अर्पितम्। इदं 15 वर्षानन्तरं ग्रीस्पक्षतः भारतस्य द्विपक्षीय राष्ट्रिय अध्यक्षीया अथवा शासनस्तरीया यात्रा वर्तते। ग्रीस्पक्षतः भारतस्य अन्तिमा आखिरी प्रधानमन्त्रीयात्रा 2008-तमे वर्षे अभवत्। केन्द्रीयकृषिमन्त्री अर्जुनमुण्डा इत्येषः प्रोक्तवान् यत् सर्वकारः प्रदर्शनकारीकृषकैः सह अग्रिमचक्रस्य वार्तायाम् MSP याचना, सस्यविविधीकरणं, परालीप्रकरणम् एव FIR समेत्य सर्वेषु प्रकरणेषु चर्चायै सन्नद्धौ वर्तते। कृषिमन्त्रिणा सामाजिक-अन्तर्जालिकसन्देशे कृषकनेतारः पञ्चमचक्रस्य चर्चायै आमन्त्रिताः। तेन प्रदर्शनकारीकृषकाः शान्तिस्थापनार्थं सम्प्रार्थिताः। केन्द्रेण कृषकाणाम् आन्दोलनम् आलक्ष्य पञ्जाबसर्वकारः व्यवस्थास्थापनार्थं सम्बोधिताः। सूत्रानुसारं केन्द्रीयगृहमन्त्रालयेन एतस्मिन् सन्दर्भे राज्यसर्वकाराय एकं परामर्शिकम् अपि प्रेषितम् आसीत्।
संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषे तन्त्रांशो अपि उपलब्धो भविष्यति। भारत-चीन-देशयोः मध्ये कोर कमाण्डर स्तरीयो उपवेशनम् अस्य मासस्य 29तमे दिनाङ्के आयोजितम्। चुशूल-मोल्डो सीमायाम् अस्य उपवेशनस्य इदम् 21तमं संस्करणम् आसीत्। विदेशमन्त्रालयेन एकस्मिन् कथने प्रोक्तं यत् गतसंस्करणस्य चर्चायां भारत-चीन-सीमाक्षेत्रयोः शान्तेः स्थापनार्थं पूर्वे लद्दाखे LAC इत्यनेन सह शेषक्षेत्रेषु विघटनस्य याचना विहिता। सौहार्दपूर्णवातावरणे सम्पन्नम् अयं वार्तायाम् उभयाम् अपि पक्षाभ्यां स्वकीये दृष्टिकोणाः प्रकटीकृताः। सहैव उभाव अपि पक्षौ प्रासङ्गिक सैन्यम् एवं राजनयिकतन्त्रमाध्यमेन सञ्चारस्थापनार्थं स्वीकृतिं ज्ञापितवन्तौ। प्रधानमन्त्री नरेन्द्रमोदी अद्य नवदिल्ल्यां रायसीनासंवादस्य 9मं संस्करणम् उद्घाटयिष्यति। ग्रीसदेशीयः प्रधानमन्त्री किरियाकोस् मित्सोताकिस् अस्मिन् उद्घाटनसत्रे मुख्यातिथित्वेन भविष्यति, अपि च मुख्ये भाषणम् अपि प्रदास्यति। एतस्मिन् त्रिदिवसात्मके संवादे शताधिकानां देशानां प्रतिनिधयः भागं भजन्ति। प्रख्यातः संवैधानिकन्यायविदः फली नरीमन इत्यस्य अद्य नवदिल्ल्यां निधनम् अभवत्। सः 95 वर्षीयः आसीत्। सः अनेकैः रोगैः अपि पीडितः आसीत्। नरीमन इत्यनेन 270+19 इत्येतः 570+19 यावत् अतिरिक्त सॉलिसिटर जनरल रूपेण कार्यं कृतम् आसीत्। सहैव आपातकालीनावधौ स्वपदात् त्यागपत्रं दत्तम् आसीत्। तस्य कार्यकालस्य महत्त्वपूर्ण अवसरः तद् आसीत् यदा 170+19तमे वर्षे सर्वोच्चन्यायालयेन सः वरिष्ठ अधिवक्तृत्वेन नियुक्तीकृतम् आसीत्। स्वकीयजीवनकालेन तेन बहुषु ऐतिहासिकप्रकरणेषु वादो विहितः। एतस्मिन् राष्ट्रीयन्यायिकनियुक्ति आयोगस्य अपि प्रकरणं विद्यते। सः 2017वर्षे पद्मविभूषणेन एवं 1919तमे वर्षे पद्मविभूषणेन सम्मानितः आसीत्। अस्मिन् अवसरे राष्ट्रपति द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखडः, प्रधानमन्त्री नरेन्द्रमोदी इत्येते च दुःखं प्रकटितवन्तः। तस्य निधनम् आलक्ष्य राष्ट्रपति द्रौपदी मुर्मुः प्रोक्तवती यत् सः न्यायवित्सु एकः महानः व्यक्तिः आसीत्। एकस्मिन् सामाजिक अन्तर्जालिकसन्देशेन उपराष्ट्रपतिः प्रोक्तवान् यत् फली नरीमन 7 दशकाधिके कार्यकाले भारतीयविधिप्रणाल्यां महान् व्यक्तिः आसीत्। प्रधानमन्त्रिणा दुःखं प्रकटीकुर्वता कथितं यत् तेन स्वकीयजीवनं सामान्यनागरिकेभ्यः न्यायं सुलभायितुं समर्पितम्। विश्व टेबल टेनिस् प्रतिस्पर्धायाम् अद्य दक्षिणकोरियादेशस्य बुसाननगरे भारतीयमहिलादलेन इटलीदलं 3-0 इति अङ्कान्तरालेन पराजितम्। अद्य अपराह्ने 1:30 भारतस्य महिलादलस्य षोडशतम चक्रे चीनी ताइपे इत्यनेन सह स्पर्धां भविष्यति। मनिका बत्रा, श्रीजा अकुला, अहिका मुखर्जी एताभिः ह्यः स्पेन् दलं पराजितं। भारतीयपुरुषदलेन न्यूजीलैण्ड् दलं 3-0 इति अङ्कान्तरालेन पराजितम्। अद्य सायं 7:30 ओडिशाराज्यस्य राउरकेलाक्षेत्रस्य बिर्सा मुण्डा हॉकी क्रीडाङ्गणे पुरुषाणां FIH यष्टिप्रतिस्पर्धा भारत-नीदरलैण्ड् दलयोः मध्ये भविष्यति। अस्य मासस्य 11 दिनाङ्के अस्य स्पर्धा भारत-नीदरलैण्ड् दलयोः पराजितम् इति वार्ताः।